शब्द साधना यूट्यूब चैनल में आप सबका बहुत बहुत स्वागत है। आज के इस वीडियो में संस्कृत दिवस विषय पर कैसे संस्कृत में भाषण दिया जा सकता है ये हम जानने वाले हैं। तो शुरू करते हैं। आदरणीयः प्रधानाचार्य महोदयः, सम्मानीयः शिक्षकः, प्रियः सहपाठिनश्च, सर्वेभ्यो मम सादरं नमस्कारः। अद्य अहं संस्कृतदिवसस्य विषये किञ्चित् वक्तुम् इच्छामि। संस्कृतभाषा अस्माकं भारतदेशस्य प्राचीना, समृद्धा, मधुरा च भाषा अस्ति। अस्याः भाषायाः साहित्यं विश्वे अत्यन्तं प्रसिद्धम् अस्ति। वेदाः, उपनिषदः, रामायणं, महाभारतं, पुराणानि तथा अनेकानि शास्त्राणि संस्कृतभाषायाम् एव लिखितानि सन्ति। संस्कृतभाषा केवलं प्राचीनभाषा नास्ति, अपितु ज्ञानस्य, संस्कृतेः, परम्परायाः च महत्त्वपूर्णं माध्यमम् अस्ति। अस्यां भाषायां महान् वैज्ञानिकः आर्यभट्ट गणितस्य तथा खगोलशास्त्रस्य अनेकानि महत्त्वपूर्णानि सिद्धान्तानि प्रतिपादितवान्। आयुर्वेदस्य, व्याकरणस्य, दर्शनस्य, साहित्यस्य च क्षेत्रेषु संस्कृतस्य महत्त्वपूर्णं योगदानम् अस्ति। संस्कृतभाषा अत्यन्तं वैज्ञानिकरूपेण व्यवस्थिता अस्ति। अस्याः व्याकरणं महर्षिणा पाणिनिना रचितेन अष्टाध्यायी ग्रन्थेन सुव्यवस्थितम् अस्ति। संस्कृतस्य शब्दाः मधुराः भवन्ति तथा तेषाम् उच्चारणम् अपि स्पष्टम् अस्ति। संस्कृतदिवसः संस्कृतभाषायाः महत्त्वं जनान् ज्ञापयितुं, प्रेरणां च दातुं मन्यते। अस्माभिः संस्कृतभाषां केवलं पाठ्यविषयरूपेण न पठितव्या, अपितु तस्याः प्रयोगः अपि करणीयः। वयं प्रतिदिनं सरलानि संस्कृतवाक्यानि वक्तुं प्रयत्नं कुर्मः चेत् अस्याः भाषायाः ज्ञानं शनैः शनैः वर्धिष्यते। संस्कृतभाषायां भारतीयसंस्कृतेः महान् निधिः निहितः अस्ति। अतः अस्माकं कर्तव्यं यत् वयं संस्कृतभाषायाः संरक्षणं, संवर्धनं च कुर्याम। संस्कृतं पठामः, संस्कृतं वदामः, संस्कृतस्य प्रचारं च कुर्मः। अन्ते अहं सर्वेभ्यो एकम् एव सन्देशं दातुम् इच्छामि। संस्कृतं पठामः, संस्कृतं वदामः, संस्कृतं सर्वत्र प्रसारयामः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।